अनुवृत्तिरस्ति। धातोरेकाचो हलादेः क्रिया समभिहारे यङ् इति सूत्रात् धातोः इति पदम् अनुवर्तते। एवञ्च सार्वधातुके इति सूत्रस्य निष्कृष्टः अर्थस्तु धातोः भावकर्मवाचिनि सार्वधातुके परे यक् विकरण प्रत्ययो भवति इति निष्कृष्टः सूत्रार्थः। तत्र पच धातोः सकर्मकत्वात् कर्मणि आख्यात प्रत्ययो भवति इति पच्यते इत्यत्र विकरण प्रत्ययः यक् श्रूयते। एवं आसधातोः अकर्मकत्वात् भवद्भिरास्यते भवता आस्यते इत्यत्र ते इत्यस्य भाववाचित्वात् मध्ये यक् विकरण प्रत्ययः श्रूयते। इदमुभयम् अस्य सूत्रस्य उदाहरणं भवति। सार्वधातुके यक् इति सूत्रेण यदा विकरण प्रत्ययः उच्यते अत्र भाष्ये प्राधान्येन त्रयः विचाराः समुपस्थापिताः विमर्शरूपेण। तत्र प्रथमो विचारः भावार्थके लकारे वचनव्यवस्था, कर्मार्थक लकारे वचनव्यवस्था, एवं कर्मणि लकारे भावलकारे च वचनव्यवस्थयोः भेदः विचार्यते। तथा द्वितीये अधिकरणे भावकर्मकर्तॄणां वाचकः कः इति विचारः स्वीक्रियते। भावार्थकत्वं किं लकारस्य उत विकरणस्य, एवं कर्मार्थकत्वम् उत आख्यातप्रत्ययस्य उत विकरणस्य इत्यधिकरणं द्वितीयं भवति। तृतीये अधिकरणे कर्मवत्कर्मणा तुल्यक्रियः इति सूत्रेण यदा कर्मवद्भावः अतिदिश्यते तत्र कर्मकर्तरि प्रयोगे पच्यते ओदन स्वयमेव इत्यत्र यकः उपसंख्यानं कर्तव्यम् उत न इति विमर्शः क्रियते। एवं एते त्रयो विचाराः भाष्ये प्राधान्येन प्रस्तुताः सन्ति। तेषु त्रिषु विचारेषु आद्यो विचारः भवति भावे प्रयोगे कर्मणि प्रयोगे च वचनव्यवस्था कीदृशी इति। इदं हि तत्र भाष्यवाक्यम्। इह पश्यामः कर्मणि द्विवचन बहुवचनान् युदाह्रियन्ते पच्येते ओदनौ पच्यन्ते ओदनाः इति। भावे पुनः एकवचनमेव आस्यते भवता आस्यते भवद्भ्याम् आस्यते भवद्भिः इति केन एतदेवं भवति इति भाष्यवाक्यम्। अस्य भाष्यवाक्यस्य अयमर्थः। कर्मणि प्रयोगे यथा चैत्रेण तण्डुलः पच्यते इत्यत्र चैत्रेण तण्डुलौ पच्येते इत्यत्र चैत्रेण तण्डुलाः पच्यन्ते इत्यत्र च कर्मणि प्रयोगे एकवचनं द्विवचनं बहुवचनं च श्रूयते। तुल्यन्यायेन भवता आस्यते भवद्भ्याम् आस्यते भवद्भिरास्यते इत्यत्रापि भावे प्रयोगे बहुवचनं तु न श्रूयते। भवता इत्यत्रापि आस्यते इति, भवद्भ्याम् इत्यत्रापि आस्यते इति, भवद्भिः इत्यत्रापि आस्यते इत्येव। अनयोः प्रयोगयोः भेदस्य बीजं किम् इति भाष्ये प्राधान्येन विमर्शः क्रियते। तत्र इदं वक्तव्यम् आपतति कर्मणि बहुवचनं तु युज्यते एव। यतः चैत्रेण तण्डुलः पच्यते इत्यत्र तण्डुलस्य एकत्वात्, तण्डुलौ पच्येते इत्यत्र तण्डुलयोर्द्वित्वात्, तण्डुलाः पच्यन्ते इत्यत्र तण्डुलानां बहुत्वाच्च, तण्डुलस्य कर्मत्वाच्च तत्कर्म अभिधातुम् एकवचनं बहुवचनं द्विवचनं च युक्तमेव। तथा भवता आस्यते भवद्भ्यामास्यते भवद्भिरास्यते इत्यत्र ते इति आख्यातप्रत्ययेन भावप्रत्ययस्य भावस्य अभिधानात् भावस्य एकत्वात् भावः संख्यां न गृह्णाति,
चैत्रेण तण्डुलः पच्यते चैत्रेण तण्डुलौ पच्येते चैत्रेण तण्डुलाः पच्यन्ते इति प्रयोगे एकवचनं द्विवचनं बहुवचनं च श्रूयते तथा भवता आस्यते भवद्भ्याम् आस्यते भवद्भिः आस्यते इत्यत्र तु एकवचनमेव इत्युक्त्वा तत्र केन एतदेवं भवति इति भाष्यस्य शङ्कावचनमस्ति। तत्र अयं साधारणः परिहारः कर्मणः अनेकत्वात् कर्मरूपं कारकं संख्यां गृह्णाति इति तत्र एकवचनं द्विवचनं बहुवचनं च न्याय्यम् भावस्तो संख्यां न गृह्णाति इति तत्र एकवचनमेव न्याय्यम्। तस्मात् अस्याः शङ्कायाः आशयः भाष्यस्य कः इति ज्ञातव्यं भवति। तत्र कैयटेन विवरणमुक्तं भावो हि द्वाभ्यां शब्दाभ्याम् अभिधीयते तथा हि अकर्मकात् धातोः यदा भावार्थे प्रत्ययः क्रियते तत्रापि तिङन्तेन भावः अभिधीयते। एवं धातोः भावार्थे घयादिषु विहितेषु तत्रापि भावः अभिधीयते। यद्यपि तिङन्ते कृदन्ते च